Recording in progress. ॐ समाधिर्नाम वैश्योऽहम्। समाधिर्नाम वैश्योऽहम्। समाधिर्नाम वैश्योऽहम्। उत्पन्नो धनिनाङ्कुले। उत्पन्नो धनिनाङ्कुले। उत्पन्नो धनिनाङ्कुले। समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनाङ्कुले। समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनाङ्कुले। समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनाङ्कुले। पुत्रदारैर्निरस्तस्य। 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 धनलोभादसाधुभिः। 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 पुत्रदारैर्निरस्तस्य धनलोभादसाधुभिः। पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः। पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः। विहीनस्य धनैर्दारैः। विहीनश्च धनैर्दारैः। विहीनश्च धनैर्दारैः। पुत्रैरादाय मे धनम्। पुत्रैरादाय मे धनम्। पुत्रैरादाय मे धनम्। विहीनस्य धनैर्दारैः पुत्रैरादाय मे धनम्। विहीनश्च धनैर्धारैः पुत्रैरादाय मे धनम्। विहीनश्च धनैर्धारैः पुत्रैरादाय मे धनम्। पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः। विहीनस्य धनैर्दारैः पुत्रैरादाय मे धनम्। पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः। विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनम्। पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः। विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनम्। वनमभ्यागतो दुःखी। वनमभ्यागतो दुःखी। वनमभ्यागतो दुःखी। निरस्तश्चाप्तबन्धुभिः। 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 वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः। वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः। वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः। सोऽहं न वेद्मि पुत्राणाम्। सोऽहं न वेद्मि पुत्राणाम्। सोऽहं न वेद्मि पुत्राणाम्। पुत्राणाम्। सोऽहं न वेद्मि पुत्राणाम्। सोऽहं न वेद्मि पुत्राणाम्। कुशलाकुशलात्मिकाम्। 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 सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकाम्। सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकाम्। सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकाम्। वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः। सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकाम्। वनमभ्यागतो दुःखी निरस्तश्चाप्त। वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः। सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकाम्। वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः। सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकाम्। Recording in progress. प्रवृत्तिं च स्वजनानां च। प्रवृत्तिं च स्वजनानां च। ప్రవృత్తిం చ स्वजनानां च। చాలేదుగా గురుగారు। నానాం చ। ప్రవృత్తిం స్వజనానాం చ। ప్రవృత్తిం స్వజనానాం చ। దారాణాం చాత్త సంస్థితः। దారాణాం చాత్ర సంస్థితః. దారాణాం చాత్ర సంస్థితః. ప్రవృత్తిం స్వజనానాం చ దారాణాం చాత్ర సంస్థితః. ప్రవృత్తిం స్వజనానాం చ దారాణాం చాత్ర సంస్థితః. ప్రవృత్తిం స్వజనానాం చ దారాణాం ప్రవృత్తిం స్వజనానాం చ ప్రవృత్తిం స్వజనానాం చ దారాణాం చాత్ర సంస్థితః. ప్రవృత్తిం స్వజనానాం చ దారాణాం చాత్ర సంస్థితః. కిన్న తేషాం గృహే క్షేమం. కిన్ను తేషాం గృహే క్షేమ క్షేమం. కిన్ను తేషాం గృహే క్షేమం. కిన్ను తేషాం గృహే క్షేమం. అక్షేమం కిన్ను సాంప్రతం. అక్షేమం కిన్ను సాంప్రతం. అక్షేమం కిన్ను సాంప్రతం. కిన్ను తేషాం గృహే క్షేమమక్షేమం కిన్ను సాంప్రతం. కిన్ను తేషాం గృహే క్షేమమక్షేమం కిన్ను సాంప్రతం. కిన్ను తేషాం గృహే క్షేమమక్షేమం కిన్ను సాంప్రతం. ప్రవృత్తిం స్వజనానాం చ దారాణాం చాత్ర సంస్థితః కిన్ను తేషాం గృహే క్షేమమక్షేమం కిన్ను సాంప్రతం. ప్రవృత్తిం స్వజనానాం చ దారాణాం చాత్ర సంస్థితః కిన్ను తేషాం గృహే క్షేమమక్షేమం కిన్ను సాంప్రతం. ప్రవృత్తిం స్వజనానాం చ దారాణాం చాత్ర సంస్థితః కిన్ను తేషాం గృహే క్షేమమక్షేమం కిన్ను సాంప్రతం. కథంతే కిన్ను సద్వృత్తాం. కథంతే కిన్ను సద్వృత్తా. కథంతే కిన్ను సద్వృత్తా. సద్వృత్తాం. కథంతే కిన్ను సద్వృత్తాం. కథంతే కిన్ను సద్వృత్తాం. దుర్వృత్తాః కిన్ను మే సుతాః. దుర్వృత్తాః కిన్ను మే సుతాః. దుర్వృత్తాః కిన్ను మే సుతాః. కథంతే కిన్ను సద్వృత్తాన్ దుర్వృత్తాః కిన్ను మే సుతాః. కథంతే కిన్ను సద్వృత్తాన్ దుర్వృత్తాః కిన్ను మే సుతాః. కథంతే కిన్ను సద్వృత్తాన్ దుర్వృత్తాః కిన్ను మే సుతాః. రాజోవాచ. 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 యైర్నిరస్తో భవాల్లుబ్ధైః. యైర్నిరస్తో భవాల్లుబ్ధైః. యైర్నిరస్తో భవాల్లుబ్ధైః. పుత్రదారాదిభిర్ధనైః. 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 యైర్నిరస్తో భవాల్లుబ్ధైః పుత్రదారాదిభిర్ధనైః. యైర్నిరస్తో భవాల్లుబ్ధైః పుత్రదారాదిభిర్ధనైః. యైర్నిరస్తో భవాల్లుబ్ధైః పుత్రదారాదిభిర్ధనైః. తేషు కిం భవత స్నేహం. తేషు కిం భవత స్నేహం. తేషు కిం భవత స్నేహం. అనుబధ్నాతి మానసం. మనుబధ్నాతి మానసం. మనుబధ్నాతి మానసం. అనుబధ్నాతి మానసం. అనుబధ్నాతి మానసం. మనుబధ్నాతి మానసం. Recording in progress. తేషు కిం భవత స్నేహం. తేషు కిం భవత స్నేహం. తేషు కిం భవత స్నేహం. అనుబధ్నాతి మానసం. అనుబధ్నాతి మానసం. అనుబధ్నాతి మానసం. తేషు కిం భవత స్నేహమనుబధ్నాతి మానసం. తేషు కిం భవత స్నేహమనుబధ్నాతి మానసం. తేషు కిం భవత స్నేహమనుబధ్నాతి మానసం. వైశ్య ఉవాచ. వైశ్య ఉవాచ. వైశ్య ఉవాచ. ఏవమేతద్యథా ప్రాహ. ఏవమేతద్యథా ప్రాహ. ఏవమేతద్యథా ప్రాహ. భవానస్మద్గతం వచః. భవానస్మద్గతౌ వచః. భవానస్మద్గతౌ వచః. ఏవమేతద్యథా ప్రాహ భవానస్మద్గతౌ వచః. ఏవమేతద్యథా ప్రాహ భవానస్మద్గతౌ వచః. ఏతద్ భవాన్ గతౌ వచః. किं करोमि न बध्नाति। किं करोमि न बध्नाति। किं करोमि न बध्नाति। मम निष्ठुरतां मनः। मम निष्ठुरतां मनः। मम निष्ठुरतां मनः। किं करोमि न बध्नाति मम निष्ठुरतां मनः। किं करोमि न बध्नाति मम निष्ठुरतां मनः। किं करोमि न बध्नाति। किं करोमि न बध्नाति मम निष्ठुरतां मनः। यैः सन्त्यज्य पितुस्नेहम्। यैः सन्त्यज्य पितृस्नेहन्। यैः सन्त्यज्य पितृस्नेहन्। Recording in progress. यैः सन्त्यज्य पितृस्नेहम्। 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 धनलुब्धैर्निराकृतः। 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 निराकृतः। धनलुब्धैर्निराकृतः। धनलुब्धैर्निराकृतः। यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः। यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः। यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः। किं करोमि न बध्नाति मम निष्ठुरतां मनः। यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः। किं करोमि न बध्नाति मम निष्ठुरतां मनः। यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः। यैः सन्त्यज्य। यैः सन्त्यज्य। किं करोमि न बध्नाति मम निष्ठुरतां मनः। सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः। किं करोमि न बध्नाति मम निष्ठुरतां मनः। सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः। पतिस्वजनहार्दं च। पतिस्वजनहार्दं च। पतिस्वजनहार्दं च। हार्दितेष्वेव मे मनः। हार्दितेष्वेव मे मनः। हार्दितेष्वेव मे मनः। पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः। पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः। पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः। किमेतन्नाभिजानामि। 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 जानन्नपि महामते। जानन्नपि महामते। जानन्नपि महामते। किमेतन्नाभिजानामि जानन्नपि महामते। किमेतन्नाभिजानामि जानन्नपि महामते। किमेतन्नाभिजानामि जानन्नपि महामते। Recording in progress. पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः। किमेतन्नाभिजानामि जानन्नपि महामते। यत्प्रेमप्रवणं चित्तम्। यत्प्रेमप्रवणं चित्तम्। यत्प्रेमप्रवणं चित्तम्। विगुणेष्वपि बन्धुषु। विगुणेष्वपि बन्धुषु। विगुणेष्वपि बन्धुषु। यत्प्रेमप्रवणं चित्तं विगुणेष्वपि बन्धुषु। यत्प्रेमप्रवणं चित्तौ विगुणेष्वपि बन्धुषु। यत्प्रेमप्रवणं चित्तौ विगुणेष्वपि बन्धुषु। तेषां कृते मे निःश्वासो। तेषां कृते मे निःश्वासो। तेषां कृते मे निःश्वासो। दौर्मनस्यं च जायते। दौर्मनस्यं च जायते। दौर्मनस्यं च जायते। तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते। तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते। तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते। यत्प्रेमप्रवणं चित्तं विगुणेष्वपि बन्धुषु। तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते। यत्प्रेम प्रवणं चित्तौ विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते। यत्प्रेम प्रवणं चित्तौ विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते। करोमि कियन्न मनस्तेष्वम्। करोमि कियन्न मनस्तेष्वम्। करोमि कियन्न मनस्तेष्वम्। प्रीतिषु निष्ठुरम्। प्रीतिषु निष्ठुरम्। प्रीतिषु निष्ठुरम्। करोमि कियन्न मनस्तेष्वप्रीतिषु निष्ठुरम्। करोमि कियन्न मनस्तेष्वप्रीतिषु निष्ठुरम्। करोमि कियन्न मनस्तेष्वप्रीतिषु निष्ठुरम्। मार्कण्डेय उवाच। मार्कण्डेय उवाच। मार्कण्डेय उवाच। ततस्तौ सहितौ विप्र। ततस्तौ सहितौ विप्र। ततस्तौ सहितौ विप्र। तं मुनिं समुपस्थितौ। तं मुनिं समुपस्थितौ। तं मुनिं समुपस्थितौ। ततस्तौ सहितौ विप्र तं मुनिं समुपस्थितौ। ततस्थौ सहितौ विप्र तं मुनिं समुपस्थितौ। ततस्थौ सहितौ विप्र तं मुनिं समुपस्थितौ। समाधिर्नाम वैश्योऽसौ। समाधिर्नाम वैश्योऽसौ। समाधिर्नाम वैश्योऽसौ। स च पार्थिव सत्तमः। स च पार्थिव सत्तमः। स च पार्थिव सत्तमः। समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः। समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः। समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः। कृत्वा तु तौ यथा न्यायम्। कृत्वा तु तौ यथा न्यायम्। कृत्वा तु तौ यथा न्यायम्। यथार्हन्तेन संविदम्। यथार्हन्ते यथार्हन्तेन संविदम्। यथार्हन्तेन संविदम्। यथार्हन्तेन संविदम्। कृत्वा तु तौ यथा न्यायं यथार्हन्तेन संविदम्। कृत्वा तु तौ यथा न्याय। कृत्वा तु तौ। कृत्वा तु तौ न्याय यथार्हन्तेन संविदम्। कृत्वा तु तौ यथा न्याय यथार्हन्तेन संविदम्। समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः। कृत्वा तु तौ यथा न्यायं यथार्हन्तेन संविदम्। समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः। कृत्वा तु तौ यथा न्याय यथार्हन्तेन संविदम्। समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः। कृत्वा तु तौ यथा न्याय यथार्हन्तेन संविदम्। उपविष्टो कथाः काश्चित्। उपविष्टौ कथाः काश्चित्। उपविष्टौ कथाः काश्चित्। चक्रतुर्वैश्य पार्थिवौ। चक्रतुर्वैश्य पार्थिवौ। चक्रतुर्वैश्य पार्थिवौ। उपविष्टौ कथाः काश्चित् चक्रतुर्वैश्य पार्थिवौ। उपविष्टौ कथाः काश्चित् चक्रतुर्वैश्य पार्थिवौ। उपविष्टौ कथाः काश्चित्। कथाः काश्चित् चक्रतुर्वैश्य पार्थिवौ। उपविष्टौ कथाः काश्चित् चक्रतुर्वैश्य पार्थिवौ। उपविष्टौ कथाः काश्चित् चक्रतुर्वैश्य पार्थिवौ। राजोवाच। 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 भगवंस्त्वामहं प्रष्टुम्। भगवंस्त्वामहं प्रष्टुम्। भगवंस्त्वामहं प्रष्टुम्। महं प्रष्टुम्। भगवंस्त्वामहं प्रष्टुम्। भगवंस्त्वां प्रष्टुम्। भगवंस्त्वामहं प्रष्टुम्। भगवंस्त्वामहं प्रष्टुम्। भगवंस्त्वामहं प्रष्टुम्। इच्छाम्येकं वदस्व तत्। इच्छाम्येकं वदस्व। तत् इच्छाम्येकं वदस्व तत्। भगवंस्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत्। भगवं स्वामहं प्रष्टुम् इच्छाम्येकौ वदस्व तत्। भगवं स्वामहं प्रष्टुम् इच्छाम्येकौ वदस्व तत्। भगवंस्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत्। भगवं स्वामहं प्रष्टुमिच्छाम्येकौ वदस्व तत्। भगवं स्वामहं प्रष्टुमिच्छाम्येकौ वदस्व तत्। दुःखाय यन्मे मनसः। दुःखाय यन्मे मनसः। दुःखाय यन्मे मनसः। स्वचित्तायत्ततो विना। स्वचित्तायत्ततां विना। स्वचित्तायत्ततां विना। दुःखाय यन्मे मनसः स्वचित्तायत्ततो विना। दुःखाय यन्मे मनसः स्वचित्तायत्ततां विना। दुःखाय यन्मे मनसः स्वचित्तायत्ततां विना। मम त्वं गतराज्यस्य। मम त्वं गतराज्यस्य। मम त्वं गतराज्यस्य। राज्याङ्गेष्वखिलेष्वपि। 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 मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि। मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि। मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि। दुःखाय यन्मे मनसः स्वचित्तायत्ततो विना। मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि। दुःखाय यन्मे मनसः स्वचित्तायत्ततां विना। मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि। दुःखाय यन्मे मनसः स्वचित्तायत्ततां विना। मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि। जानतोऽपि यथाज्ञस्य। जानतोऽपि यथाज्ञस्य। जानतोऽपि यथाज्ञस्य। किमे तन्मुनिसत्तमा। किमे तन्मुनिसत्तमा। किमे तन्मुनिसत्तमा। जानतोऽपि यथाज्ञस्य किमे तन्मुनिसत्तमा। जानतोऽपि यथाज्ञस्य किमे तन्मुनिसत्तमा। जानतोऽपि यथाज्ञस्य किमे तन्मुनिसत्तमा। अयं च निकृतः पुत्रैर्। अयं च निकृतः पुत्रैर्। अयं च निकृतः पुत्रैर्। दारैर्भृत्यैस्तथोज्झितः। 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 अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः। अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः। अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः। जानतोऽपि यथाज्ञस्य किमे तन्मुनिसत्तमा। अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः। जानतोऽपि यथाज्ञस्य किमे तन्मुनिसत्तमा। अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः। जानतोऽपि यथाज्ञस्य किमे तन्मुनिसत्तमा। अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः। स्वजनेन च सन्त्यक्तः। स्वजनेन च सन्त्यक्तः। स्वजनेन च सन्त्यक्तः। तेषु हार्दी तथाप्यति। तेषु हार्दी तथाप्यति। तेषु हार्दी तथाप्यति। स्वजनेन च सन्त्यक्तस्तेषु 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 हार्दी तथाप्यति। सन्त्यक्तस्तेषु हार्दी तथा। सन्त्यक्तस्तेषु स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति। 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 एवमेष तथाहञ्चद्। एवमेष तदाहञ्चद्। एवमेष तथाहञ्चत् द्वावप्यत्यन्तदुःखितौ। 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 एवमेष तथाहञ्च द्वावप्यत्यन्तदुःखितौ। एवमेष तथाहञ्च द्वावप्यत्यन्तदुःखितौ। एवमेष तथाहञ्च एवमेष तथाहञ्च द्वावप्यत्यन्तदुःखितौ। स्वजनेन च एवमेष तथाहञ्च द्वावप्यत्यन्तदुःखितौ। स्वजनेन च सन्त्यक्तस्तेषु हार्दे तथाप्यति। एवमेष तथाहञ्च द्वावप्यत्यन्तदुःखितौ। स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति। एवमेष तथाहञ्च द्वावप्यत्यन्तदुःखितौ। स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति। एवमेष तथाहञ्च द्वावप्यत्यन्तदुःखितौ। दुष्टदोषेऽपि विषये। दृष्टदोषेऽपि विषये। दृष्टदोषेऽपि विषये। ममत्वाकृष्टमानसौ। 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 दुष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ। दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ। दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ। तत्किमेतन्महाभाग। किमेतन्महाभाग। तत्किमेतन्महाभाग। यन्मोहो ज्ञानिनोरपि। यन्मोहो ज्ञानिनोरपि। यन्मोहो ज्ञानिनोरपि। तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि। तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि। तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि। दुष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ। तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि। दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ। तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि। दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ। तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि। ममास्य च भवत्येषा। ममास्य च भवत्येषा। ममास्य च भवत्येषा। विवेकान्धस्य मूढता। विवेकान्धस्य मूढता। विवेकान्धस्य मूढता। ममास्य च भवत्येषा विवेकान्धस्य मूढता। ममास्य च भवत्येषा विवेकान्धस्य मूढता। ममास्य च भवत्येषा विवेकान्धस्य मूढता। ऋषिरुवाच। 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 ज्ञानमस्ति समस्तस्य। ज्ञानमस्ति समस्तस्य। ज्ञानमस्ति समस्तस्य। जन्तोर्विषयगोचरे। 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 ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे। ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे। ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे। विषयस्य महाभाग। विषयश्च महाभाग। विषयश्च महाभाग। याति चैवं पृथक् पृथक्। याति चैवं पृथक् पृथक्। याति चैवं पृथक् पृथक्। विषयस्य महाभाग याति चैवं पृथक् पृथक्। विषयश्च महाभाग याति चैवं पृथक् पृथक्। विषयश्च महाभाग याति चैवं पृथक् पृथक्। दिवान्धाः प्राणिनः केचिद्। दिवान्धाः प्राणिनः केचिद्। दिवान्धाः प्राणिनः केचिद्। दात्रावन्धास्तथा परे। दात्रावन्धास्तथा परे। दात्रावन्धास्तथा परे। दिवान्धाः प्राणिनः केचिद् रात्रावन्धास्तथा परे। दिवान्धाः प्राणिनः केचिद् रात्रावन्धास्तथा परे। दिवान्धाः प्राणिनः केचिद् रात्रावन्धास्तथा परे। विषयश्च महाभाग याति चैवं पृथक् पृथक्। दिवान्धाः प्राणिनः केचिद् रात्रावन्धास्तथा परे। विषयश्च महाभाग याति चैवं पृथक् पृथक्। दिवान्धाः प्राणिनः केचिद् रात्रावन्धास्तथा परे। विषयश्च महाभाग याति चैवं पृथक् पृथक्। दिवान्धाः प्राणिनः केचिद् रात्रावन्धास्तथा परे। बन्धास्तथा परे। देवान्धाः प्राणिनः केचिद्रात्रावन्दास्तदा परे। ವಂಧ ಮಹಾಪ್ರಾಣ। दिवान्धाः प्राणिनः केचिद्रात्रावन्धास्तथा परे। विषयश्च महाभाग याति चैवं पृथक् पृथक्। दिवान्धाः प्राणिनः केचिद्रात्रावन्धास्तथा परे। ಕೇಚಿದ್ದಿವ ತಥಾ ರಾತ್ರೌ। केचिद्दिवा तथा रात्रौ, केचिद्दिवा तथा रात्रौ। ಪ್ರಾಣಿನಸ್ತುಲ್ಯದೃಷ್ಟಯಃ। प्राणिनस्तुल्यदृष्टयः, प्राणिनस्तुल्यदृष्टयः। ಕೇಚಿದ್ದಿವ ತಥಾ ರಾತ್ರೌ ಪ್ರಾಣಿನಸ್ತುಲ್ಯದೃಷ್ಟಯಃ। केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः, केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः। ಜ್ಞಾನಿನೋ ಮನುಜಾಃ ಸತ್ಯಂ। ज्ञानिनो मनुजाः सत्यम्। ಮನುಜಾಃ ಸತ್ಯಂ। ज्ञानिनो मनुजाः सत्यम्, ज्ञानिनो मनुजाः सत्यम्। ಕಿಂತು ತೇನ ಹಿ ಕೇವಲಂ। तेन हि केवलम्, किन्तु तेन हि केवलम्। ಜ್ಞಾನಿನೋ ಮನುಜಾಃ ಸತ್ಯಂ ಕಿಂತು ತೇನ ಹಿ ಕೇವಲಂ। ज्ञानिनो मनुजाः सत्यम् किन्तु तेन हि केवलम्, ज्ञानिनो मनुजाः सत्यम् किन्तु तेन हि केवलम्। ಕೇಚಿದ್ದಿವ ತಥಾ ರಾತ್ರೌ ಪ್ರಾಣಿನಸ್ತುಲ್ಯದೃಷ್ಟಯಃ ಜ್ಞಾನಿನೋ ಮನುಜಾಃ ಸತ್ಯಂ ಕಿಂತು ತೇನ ಹಿ ಕೇವಲಂ। केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजाः सत्यम् किन्तु तेन हि केवलम्। केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजाः सत्यम् किन्तु तेन हि केवलम्। ಯತೋ ಹಿ ಜ್ಞಾನಿನಃ ಸರ್ವೇ। यतो हि ज्ञानिनः सर्वे, यतो हि ज्ञानिनः सर्वे। ಪಶುಪಕ್ಷಿಮೃಗಾದಯಃ। पशुपक्षिमृगादयः, पशुपक्षिमृगादयः। ಯತೋ ಹಿ ಜ್ಞಾನಿನಃ ಸರ್ವೇ ಪಶುಪಕ್ಷಿಮೃಗಾದಯಃ। यतो हि ज्ञानिनः ಯತೋ सर्वे ಹಿ ಗ ಸಂಯುಕ್ತಾಕ್ಷರ ಯತೋ ಹಿ ಜ್ಞಾನಿನಃ ಸರ್ವೇ। यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः, यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः। ಜ್ಞಾನಂಚ ತನ್ಮನುಷ್ಯಾಣಾಂ। ज्ञानं च तन्मनुष्याणां, ज्ञानं च तन्मनुष्याणां। ಯತ್ತೇಷಾಂ ಮೃಗಪಕ್ಷಿಣಾಂ। यत्तेषां मृगपक्षिणां, यत्तेषां मृगपक्षिणां। ಜ್ಞಾನಂಚ ತನ್ಮನುಷ್ಯಾನಾ ಯತ್ತೇಷಾಂ ಮೃಗಪಕ್ಷಿಣಾಂ। ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां, ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणाम्। ಯತೋ ಹಿ ಜ್ಞಾನಿನಃ ಸರ್ವೇ ಪಶುಪಕ್ಷಿಮೃಗಾದಯಃ ಜ್ಞಾನಂಚ ತನ್ಮನುಷ್ಯಾಣಾ ಯತ್ತೇಷಾಂ ಮೃಗಪಕ್ಷಿಣಾಂ। यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणाम्। यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणाम्। Recording in progress. ಮನುಷ್ಯಾನಾಂಚ ಯತ್ತೇಷಾಂ। मनुष्याणां च यत्तेषां, मनुष्याणां च यत्तेषां। ತುಲ್ಯಮನ್ಯತ್ತಥೋಭಯೋಃ। तुल्यमन्यत्तथोभयोः, तुल्यमन्यत्तथोभयोः। ಮನುಷ್ಯಾನಾಂಚ ಯತ್ತೇಷಾಂ ತುಲ್ಯಮನ್ಯತ್ತಥೋಭಯೋಃ। मनुष्याणां च यत्तेषां तुल्यमन्यत्ततो तथोभयोः, मनुष्याणां च यत्तेषां तुल्यमन्यत्तथोभयोः। ಜ್ಞಾನೇಪಿ ಸತಿ ಪಶ್ಯೈತಾನ್। ज्ञानेऽपि सति पश्यैतान्, ज्ञानेऽपि सति पश्यैतान्। ಪತಂಗಾಂಛಾವಚಂಚುಷು। पतङ्गाञ्छावचञ्चुषु, पतङ्गाञ्छावचञ्चुषु। ಜ್ಞಾನೇಪಿ ಸತಿ ಪಶ್ಯೈತಾನ್ ಪತಂಗಾಂಛಾವಚಂಚುಷು। ज्ञानेऽपि सति पश्यैतान् पतङ्गाञ्छावचञ्चुषु, ज्ञानेऽपि सति पश्यैतान् पतङ्गाञ्छावचञ्चुषु। ಮನುಷ್ಯಾನಾಂಚ ಯತ್ತೇಷಾಂ ತುಲ್ಯಮನ್ಯತ್ತಥೋಭಯೋಃ ಜ್ಞಾನೇಪಿ ಸತಿ ಪಶ್ಯೈತಾನ್ ಪತಂಗಾಂಛಾವಚಂಚುಷು। मनुष्याणां च यत्तेषां तुल्यमन्यत्तथोभयोः ज्ञानेऽपि सति पश्यैतान् पतङ्गाञ्छावचञ्चुषु। मनुष्याणां च यत्तेषां तुल्यमन्यत्तथोभयोः ज्ञानेऽपि सति पश्यैतान् पतङ्गाञ्छावचञ्चुषु। ಕನಮೋಕ್ಷಾದೃತಾನ್ ಮೋಹಾತ್। कणमोक्षादृतान्मोहा, कणमोक्षादृतान्मोहा। ಮೋಹಾತ್, ಕಣಮೋಕ್ಷಾದೃತಾನ್ ಮೋಹಾತ್। कणमोक्षादृतान्मोहात्, कणमोक्षादृतान्मोहात्। ಪೀಡ್ಯಮಾನಾನಪಿ ಕ್ಷುಧಾ। पीड्यमानानपि क्षुधा, पीड्यमानानपि क्षुधा। ಕಣಮೋಕ್ಷಾದೃತಾನ್ ಮೋಹಾತ್ ಪೀಡ್ಯಮಾನಾನಪಿ ಕ್ಷುಧಾ। कणमोक्षादृतान्मोहात् पीड्यमानानपि क्षुधा, कणमोक्षादृतान्मोहात् पीड्यमानानपि क्षुधा। ಮಾನುಷ ಮನುಜ ವ್ಯಾಘ್ರ। मानुषा मनुजव्याघ्र, मानुषा मनुजव्याघ्र। ಸಾಭಿಲಾಷಾ ಸುತಾನ್ ಪ್ರತಿ। साभिलाषास्तु तान् प्रति, साभिलाषास्तु तान् प्रति। ಮಾನುಷ ಮನುಜ ವ್ಯಾಘ್ರ ಸಾಭಿಲಾಷಾ ಸುತಾನ್ ಪ್ರತಿ। मानुषा मनुजव्याघ्र साभिलाषास्तु तान् प्रति, मानुषा मनुजव्याघ्र साभिलाषास्तु तान् प्रति। ಸಾಭಿಲಾಷಾ ಸುತಾನ್ ಪ್ರತಿ। मानुषा मनुजव्याघ्र साभिलाषास्तु तान् प्रति, मानुषा मनुजव्याघ्र साभिलाषास्तु तान् प्रति। ಕಣಮೋಕ್ಷಾದೃತಾನ್ ಮೋಹಾತ್ ಪೀಡ್ಯಮಾನಾನಪಿ ಕ್ಷುಧಾ ಮಾನುಷ ಮನುಜ ವ್ಯಾಘ್ರ ಸಾಭಿಲಾಷಾ ಸುತಾನ್ ಪ್ರತಿ। कणमोक्षाद्धृतान्मोहात् पीड्यमानानपि क्षुधा मानुषा मनुजव्याघ्र साभिलाषास्तु तान् प्रति। ಲೋಭಾತ್ చేయండి। कणमोक्षाद्धृतान्मोहात् पीड्यमानानपि क्षुधा मानुषा मनुजव्याघ्र साभिलाषास्तु तान् प्रति। లోభాత్యత్యుపకారాయ। लोभात् प्रत्युपकाराय, लोभात् प्रत्युपकाराय। నన్వేతాన్ కిన్న పశ్యసి। तान् किन्न पश्यसि, नन्वेतान् किन्न पश्यसि। లోభాత్ ప్రత్యుపకారాయ నన్వేతాన్ కిన్న పశ్యసి। लोभात् प्रत्युपकाराय नन्वेतान् किन्न पश्यसि, लोभात् प्रत्युपकाराय नन्वेतान् किन्न पश्यसि। తథాపి మమ తావత్తే। तथापि मम तावत्ते, तथापि मम तावत्ते। మోహగత్తే నిపాతితాః। मोहगर्ते निपातिताः, मोहगर्ते निपातिताः। తథాపి మమ తావత్తే మోహగత్తే నిపాతితాః। तथापि मम तावर्ते मोहगर्ते निपातिताः, तथापि मम तावर्ते मोहगर्ते निपातिताः। లోభాత్యత్యుపకారాయ నన్వేతాన్ కిన్న పశ్యసి తథాపి మమ తావత్తే మోహగత్తే నిపాతితాః। लोभात् प्रत्युपकाराय नन्तान् किन्न पश्यसि तथापि मम तावत्ते मोहगर्ते निपातिताः। लोभात् प्रत्युपकाराय नन्तान् किन्न पश्यसि तथापि मम तावर्ते मोहगर्ते निपातिताः। మహామాయా ప్రభావేణ। महामाया प्रभावेण, महामाया प्रभावेण। సంసారస్థితికారిణా। संसारस्थितिकारिणा, संसारस्थितिकारिणा। మహామాయా ప్రభావేణ సంసారస్థితికారిణా। महामाया प्रभावेण संसारस्थितिकारिणा, महामाया प्रभावेण संसारस्थितिकारिणा। తన్నాత్ర విస్మయః కార్యో। तन्नात्र विस्मयः कार्यो, तन्नात्र विस्मयः कार्यो। యోగ నిద్రా జగత్పతేః। योगनिद्रा जगत्पतेः, योगनिद्रा जगत्पतेः। తన్నాత్ర విస్మయః కార్యో యోగ నిద్రా జగత్పతేః। तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः, तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः। మహామాయా ప్రభావేణ సంసారస్థితికారిణా తన్నాత్ర విస్మయః కార్యో యోగ నిద్రా జగత్పతేః। महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः। महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः। మహామాయా హరేశ్చైషా। महामाया हरेश्चैषा, महामाया हरेश्चैषा। తయా సమ్మోహ్యతే జగత్। तया सम्मोह्यते जगत्, तया सम्मोह्यते जगत्। మహామాయా హరేశ్చైషా తయా సమ్మోహ్యతే జగత్। महामाया हरिश्चेषा तया सम्मोह्यते जगत्। महामाया तया सम्मोह्यते जगत्। ज्ञानिनामपि चेतांसि। ज्ञानिनामपि चेतांसि। ज्ञानिनामपि चेतांसि। देवी भगवती हि सा। देवी भगवती हि सा। देवी भगवती हि सा। ज्ञानिनामपि चेतांसि देवी भगवती हि सा। ज्ञानिनामपि चेतांसि देवी भगवती हि सा। ज्ञानिनामपि चेतांसि देवी भगवती हि सा। మహామాయా హరేశ్చైషా తయా సమ్మోహ్యతే జగత్ జ్ఞానినామపి చేతాంసి దేవీ భగవతీ హి సా. माया हरिश्चैषा तया सम्मोह्यते जगत्। ज्ञानिनामपि चेतांसि भगवती हि सा। महामाया हरिश्चैषा तया सम्मोह्यते जगत्। ज्ञानिनामपि चेतांसि देवी भगवती हि सा। బలాదాకృష్య మోహాయ. बलादाकृष्य मोहाय। बलादाकृष्य मोहाय। మహామాయా ప్రయచ్చతి. महामाया प्रयच्छति। महामाया प्रयच्छति। బలాదాకృష్య మోహాయ మహామాయా ప్రయచ్చతి. बलादाकृष्य मोहाय महामाया प्रयच्छति। बलादाकृष्य मोहाय महामाया प्रयच्छति। తయా విసృజ్యతే విశ్వం. तया विसृज्यते विश्वम्। तया विसृज्यते विश्वम्। జగదేతచ్చరాచరం. जगदेतच्चराचरम्। जगदेतच्चराचरम्। తయా విసృజ్యతే విశ్వం జగదేతచ్చరాచరం. तया विसृज्यते विश्वं जगदेतच्चराचरम्। तया विसृज्यते विश्वं जगदेतच्चराचरम्। బలాదాకృష్య మోహాయ మహామాయా ప్రయచ్చతి తయా విసృజ్యతే విశ్వం జగదేతచ్చరాచరం. बलादाकृष्य मोहाय महामाया प्रयच्छति। మహామాయా ప్రయచ్చతి. बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगदेतच्चराचरम्। बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगदेतच्चराचरम्। సైషా ప్రసన్నా వరద. सैषा प्रसन्ना वरदा। सैषा प्रसन्ना वरदा। నృణాం భవతి ముక్తయే. नृणां भवति मुक्तये। नृणां भवति मुक्तये। సైషా ప్రసన్నా వరదా నృణాం భవతి ముక్తయే. सैषा प्रसन्ना वरदा नृणां भवति मुक्तये। सैषा प्रसन्ना वरदा नृणां भवति मुक्तये। సా విద్యా పరమా ముక్తేర్. सा विद्या परमा मुक्तेर्। सा विद्या परमा मुक्तिर्। హేతుభూతా సనాతనే. हेतुभूता सनातनी। हेतुभूता सनातनी। సా విద్యా పరమా ముక్తేర్హేతుభూతా సనాతనే. सा विद्या परमा मुक्तेर्हेतुभूता सनातनी। सा विद्या परमा मुक्तेर्हेतुभूता सनातनी। సైషా ప్రసన్నా వరదా నృణాం భవతి ముక్తయే సా విద్యా పరమా ముక్తేర్హేతుభూతా సనాతనే. सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी। सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी। సంసార బంధ హేతుశ్చ. संसारबन्धहेतुश्च। संसारबन्धहेतुश्च। సైవ సర్వేశ్వరేశ్వరీ. सैव सर्वेश्वरीश्वरी। सैव सर्वेश्वरीश्वरी। సంసార బంధ హేతుశ్చ సైవ సర్వేశ్వరేశ్వరీ. संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी। संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी। రాజోవాచ. राजोवाच। राजोवाच। భగవాన్ కాహి సా దేవి. भगवान् का हि सा देवी। भगवान् का हि सा देवी। మహామాయేతి యాం భవాన్. महामायेति यां भवान्। महामायेति यां भवान्। భగవన్ కాహి సా దేవి మహామాయేతి యాం భవాన్. भगवन् का हि सा देवी महामायेति यां भवान्। भगवन् का हि सा देवी महामायेति यां भवान्। బ్రవీతి కథముత్పన్నా. कथमुत्पन्ना। ब्रवीति कथमुत्पन्ना। ब्रवीति कथमुत्पन्ना। ब्रवीति कथमुत्पन्ना। सा कर्मास्याश्च किं द्विज। सा कर्मास्याश्च किं द्विज। सा कर्मास्याश्च किं द्विज। ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विज। ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विज। सा कर्मास्याश्च किं द्विज। ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विज। Recording in progress. यत्प्रभावाच सा देवी। यत्प्रभावा च सा देवी। यत्प्रभावा च सा देवी। यत्स्वरूपा यदुद्भवा। स्वरूपा यदुद्भवा। यत्स्वरूपा यदुद्भवा। यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा। यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा। यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा। ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विज। यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा। ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विज। यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा। ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विज। यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा। तत्सर्वं श्रोतुमिच्छामि। तत्सर्वं श्रोतुमिच्छामि। तत्सर्वं श्रोतुमिच्छामि। त्वत्तो ब्रह्मविदां वर। त्वत्तो ब्रह्मविदां वर। त्वत्तो त्वत्तो ब्रह्मविदां वर। त्वत्तो ब्रह्मविदां वर। त्वत्तो ब्रह्मविदां वर। तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदां वर। तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदं वर। तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदं वर। విదం వర కాదు, విదాం వర, దాకి దీర్ఘం. तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदां वर। तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदां वर। ఓం. ఓం వైశ్య ఉవాచ సమాధిర్నామ వైశ్యోహముత్పన్నో ధనినాంకులే పుత్రదారైర్నిరస్తస్య ధనలోభాద్ సాధుభిः విహీనస్య ధనైర్దారైః పుత్రైరాదాయ మే ధనం వనమభ్యాగతో దుఃఖే నిరస్తశ్చాప్తబంధుభిः సోహం న వేద్మి పుత్రాణాం కుశలాకుశలాత్మికాం ప్రవృత్తిం స్వజనానాం చ దారాణాం చాత్త సంస్థితః కిన్ను తేషాం గృహే క్షేమమక్షేమం కిన్ను సాంప్రతం కథంతే కిన్ను సద్వృత్తాన్ దుర్వృత్తాః కిన్ను మే సుతాః. రాజోవాచ యైర్నిరస్తో భవాలుబ్ధై పుత్రదారాదిభిర్ధనైః తేషు కిం భవత స్నేహమనుబధ్నాతి మానసం. వైశ్య ఉవాచ ఏవమేతద్యథా ప్రాహ భవానస్మద్గతం వచః కిం కరోమి న బధ్నాతి మమ నిష్ఠురతాం మనః యైः సంత్యజ్య పితృస్నేహం ధనలుబ్ధై నిరాకృతః పతిస్వజనహార్దం చ హార్దితేష్వేవ మే మనః కిమేతన్నాభిజానామి జానన్నపి మహామతే. యత్ప్రేమ ప్రవణం చ త్వం విగుణేష్వపి బంధుషు తేషాం కృతే మే నిశ్వాసో దౌర్మనస్యం చ జాయతే. కరోమి కిం యన్న మనస్తేష్వప్రీతిషు నిష్ఠురం. మార్కండేయ ఉవాచ తతస్తౌ సహితౌ విప్రతం మునిం సముపస్థితౌ సమాధిర్నామ వైశ్యోऽసౌ స చ పార్థివ సత్తమః కృత్వా తతౌ యథా న్యాయం యథార్హంతేన సంవిదం ఉపవిష్టౌ కథా కాచిత్ చక్రతుర్వైశ్య పార్థివౌ. రాజోవాచ భగవంస్త్వామహం ప్రష్టుమిచ్ఛామ్యేకం వదస్వ తత్ దుఃఖాయ యన్మే మనసస్వచిత్తాయ తతాం వినా మమ త్వం గత రాజ్యస్య రాజ్యాంగేష్వఖిలేష్వపి జానతోపి యథాజ్ఞస్య కిమే తన్ముని సత్తమ అయం చ నికృతః పుత్రైర్దారైర్భృతైస్తథోజ్జితः స్వజనేన చ సంత్యక్తస్తేషు హార్దే తథాప్యతి ఏవమేష తథాహం చ ద్వావప్యత్యంత దుఃఖితౌ దుష్టదోషేపి విషయే మమ త్వాకృష్టమానసౌ. तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता। ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयस्य महाभाग याति चैवं पृथक् पृथक्। दिवान्धाः प्राणिनः केचिद्रात्रावन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः। ज्ञानिनो मनजा सत्यं किन्तु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः। ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत्तथोभयोः। ज्ञानेऽपि सति पश्यैतान् पतङ्गाञ्छावचञ्चुषु कणमोक्षाद्दुतान् मोहात् पीड्यमानानपि क्षुधा मानुषामनुजव्याघ्रसाभिलाषाः सुतान् प्रति लोभात्यत्युपकाराय नन्वेतान् किन्न पश्यसि तथापि मतावत्ते मोहगत्ते निपातिताः। महामाया प्रभावेण संसारस्थितिकारिणां तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः। महामाया हरिश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगदेतच्चराचरं। सैषा प्रसन्ना वरदानुनां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातने संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी। राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विजा यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्म विदां वर। ॐ।